श्रीगणेशस्तोत्रम्। श्रीगणेशाय नमः। नारद उवाच। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्या मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद्गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपतेः त्रैलोक्यमोहनकवचं। श्रीगणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूज्यते यः सुरैरपि। श्रीमन्महागणपतेः कवचस्य ऋषिः शिवः गणपतिर्देवता च गायत्री छन्दः एव च। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। शक्तिः स्वाहा ग्लैं बीजं विनियोगस्य कीर्तितः। अथ न्यासः। ॐ श्रीं ह्रीं क्लीं अङ्गुष्ठाभ्यां नमः। ग्लौं गं गणपतये तर्जनीभ्यां नमः। वरवरद मध्यमाभ्यां नमः। सर्वजनं मे अनामिकाभ्यां नमः। वसमानाय कनिष्ठिकाभ्यां नमः। स्वाहाकर्तलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। ध्यानं। हस्तीन्द्राननमिन्दुचूर्णमरुणच्छायं त्रिनेत्रं रसा दाश्लिष्टं प्रियया सपद्मकरया स्वाङ्कस्थया सन्ततं बीजापूरगदाधनुस्त्रिशिखियुक्चक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाणरत्नकलशान् हस्तैर्वहन्तं भजे। अथ कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं। हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्या माग्नेयां गणपस्तथा। दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः। प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः। कौबेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः। अथो गणपतिः पातु ऊर्ध्वं पातु विनायकः। एताभ्यो दशदिग्भ्यस्तु पातु नित्यं गणेश्वरः। इदं कवचमाहात्म्यं न देयं यस्य कस्यचित्। यस्य स्मरणमात्रेण मृत्योर्मृत्युः भवेत् स्वयम्। इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम्। सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये। महागणपतेर्यद्दिव्यं कवचं मनमुखोदितं। गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः। त्रिहसकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः। देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु। देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत्। अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकं। ततस्तु सिद्धकवचः पूर्णतामदनोपमः। मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजायते। वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत्। अपि वर्षसहस्रायाः पूजायाः फलमापुनुयात्। विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि। कण्ठे वा दक्षिणे बाहौ स कुर्याद्दासवज्जगत्। त्रैलोक्यं शोभवत्येव त्रैलोक्यविजयी भवेत्। तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च। मान्यानि कुसुमानीव सुखदानि भवन्ति हि। स्पर्धान् निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत्। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि। सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं। श्रीरुद्रयामले गणपतेः त्रैलोक्यमोहनं कवचं सम्पूर्णं। बाणकृतं मन्त्रराज शिवस्तोत्रम्। ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच। इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक। मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच। वन्दे सुराणां सारं च सुरेशं नीललोहितं। योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं। ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं। तपसां फलदातारं दातारं सर्वसम्पदां। तपोरूपं तपोबीजं तपोधनधनं वरं। वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः। कारणं भुक्तिमुक्तीनां नरकार्णवतारणम्। आशुतोषं प्रसन्नास्यं करुणामयसागरं। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं। ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं। विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं। जलरूपमग्निरूपमाकाशरूपमीश्वरं। वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम्। आत्मनः स्वपदं दातुं समर्थमवलीलया। भक्तजीवनमीशं च भक्तानुग्रहकारकं। वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम्। अपरिच्छिन्नमीशान महो वाङ्मनसोह परं। व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं। त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम्। इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः। प्रणमत्सङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने। कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः। स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः। संयतश्च हविष्याशे प्रणम्य शङ्करं गुरुं। गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः। अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतम्। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं। स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवं। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः। मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज। तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते। अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः। अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः। बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः। ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां। नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं। शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। ऋणमोचन महागणपतिस्तोत्रम्। अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषिः। अनुष्टुप् छन्दः। श्रीऋणमोचक महागणपतिर्देवता। मम ऋणमोचन महागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणैः पूजितं रक्तगन्धैः। क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं। ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलम्। षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तमेकं ब्रह्म सनातनम्। एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलम्। महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं। कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं। रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं। पीतपुष्पं प्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं। होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं। चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्वऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः। षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। श्रीब्रह्माण्डपुराणे श्रीऋणमोचनमहागणपतिस्तोत्रं सम्पूर्णम्। ऋणहरण गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं। षणाम्नाय समायुक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिवः सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्रीऋणहरण महागणपतिस्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः श्रीऋणहरण महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेश अङ्गुष्ठाभ्यां नमः। ऋणं छिन्धि तर्जनीभ्यां नमः। वरेण्यं मध्यमाभ्यां नमः। हुं अनामिकाभ्यां नमः। नमः कनिष्ठिकाभ्यां नमः। फट् करतलकरपृष्ठाभ्यां नमः। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। पञ्चपूजाः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रं ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फलन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग्वाञ्छितं फलमापुनुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीकृष्णयामलतन्त्रान्तर्गतं ऋणहरणगणपतिस्तोत्रं सम्पूर्णम्। एकदन्त गणेशस्तोत्रम्। श्रीगणेशाय नमः। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखाः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्यतं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुवुर्हर्षसंयुक्ता एकदन्तं गणेश्वरम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकम्। सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमायया। तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं। नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं। सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै। आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम्। अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं। सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव। सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं। तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव। तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवञ्च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वञ्च विभासि नित्यं। बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खे वै। आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः। त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापः प्रवहन्ति नद्यः। सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं। यदाज्ञया शैलगणोऽचलो वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः। यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः। यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति। अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच। एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै। तूष्णीं भावं प्रपद्यैव ननृतुर्हर्षसंयुताः। सतानुवाच प्रतीतात्मा हेकदन्तः स्तवेन वै। जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः। एकदन्त उवाच। प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल। वृणुध्वं वरदोऽहं वो दास्यामि मनसीप्सितम्। भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम। भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं लभते धनधान्यकम्। गजास्वादिकमत्यन्तं राज्यभोगं लभेद्ध्रुवम्। भुक्तिमुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता। 21 वारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै। एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम्। श्री एकदन्तस्तोत्रं सम्पूर्णम्। सर्वेष्टप्रदं गजाननस्तोत्रम्। श्रीगणेशाय नमः। कपिल उवाच। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। साङ्ख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णुरूपाय नेतिधारिणां शङ्कराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लम्बोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषामभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगाद्भक्तमुत्तमम् हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेशाय नमः। त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत्। धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः। त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः। त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तत्र पुत्रो भविष्यामि गणासुरवधाय च। श्रीमुद्गलपुराणे गजाननस्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्मीकृतं गणपतिस्तोत्रम्। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जिता। योगशान्तिप्रदात्रे ते सदा योगिस्वरूपिणे। अनादये गणेशायादिमध्यान्तस्वरूपिणे। आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः। ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते। कर्माकर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन। सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवो भवत्। धन्यौ मे जनकौ नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। साश्रुयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितम्। दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिं प्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्रीमहालक्ष्मीकृतं गणपतिस्तोत्रं सम्पूर्णम्।